श्री गुरुभ्यो नमः। निगमाय सुकर्मबोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने। यत्कृपालेशमात्रेण पुरुषार्थचतुष्टयं प्राप्यते तमहं वन्दे गोविन्दं भक्तवत्सलम् अनन्तगुणसम्पन्नम् अनन्तभजनप्रियम् अनन्तरूपिणं वन्दे गुरुमानन्दरूपिणम्। न्यायप्रकाशीय विचारः प्रचलति। सोमयागयोः एकरूपेण अर्थात् गौणसामानाधिकरण्येन अथवा वैयधिकरण्येन अन्वयः भवतु इति पूर्वपक्षिणा पृष्टं। तदुपरि सिद्धान्तिना एवं स्वीक्रियमाणे अनेके दोषाः भवन्ति। अतः वैयधिकरण्येन वा सामानाधिकरण्येन वा अर्थात् एकरूपतया अन्वयः न सम्भवति। मत्वर्थलक्षणां स्वीकृत्य सोमवता यागेन इष्टं भावेत् इत्येव वाक्यार्थः भवति इति सिद्धान्तिना प्रदर्शितम्। तदुपरि पूर्वपक्षिणा प्रश्नः क्रियते, ननु यजेत इत्यत्र यागस्य न करणत्वेन नापि साध्यत्वेन उपस्थितिः तद्वाचकतृतीयाद्यभावात्, किन्तु भावनायां यागसम्बन्धमात्रं प्रतीयते। यागस्य च भावनासम्बन्धः करणत्वेन साध्यत्वेन च सम्भवति। तत्र करणत्वांशम् आदाय फलसम्बन्धः, साध्यत्वांशम् आदाय गुणसम्बन्धश्च स्यात् इति चेत् मैवं यद्यपि भावनायां यागस्य सम्बन्धमात्रं प्रतीयते तथापि करणत्वेन उपस्थितिदशायां न साध्यत्वेन उपस्थितिः सम्भवति। विरोधात् विरुद्धत्रिकद्वयापत्तेश्च तदवश्यं यागेन स्वर्गं भावयेत् इति करणत्वेन अन्वये सति पश्चात् सोमेन यागं भावयेत् इति साध्यत्वेन अन्वयः वक्तव्यः। ततश्च वाक्यभेदः न च प्रत्ययाभिहितभावनास्वरूपे यागस्वरूपमात्रम् अन्वेति इति वक्तुं युक्तं। कारकाणामेव क्रियान्वयात् तत्सिद्धं सोमस्य न सामानाधिकरण्येन वैयधिकरण्येन वा अन्वयः सम्भवति इति। इत्थं ग्रन्थपङ्क्तिः भवति। यजेत इति तिङन्तं तप्रत्ययस्य अर्थः भवति भावना। यजधातुः धात्वर्थः यागः। एवं यागभावना विधीयते इति आपाततः प्रतीयते। यागस्य भावनायां सम्बन्धः भावनया साकं सम्बन्धः प्रतीयते। सः सम्बन्धः यः कोऽपि भवितुमर्हति। कदाचित् यागस्य साध्यत्वेन वा भवति, कदाचित् साधनत्वेन वा भवितुम् अर्हति। एवं यागस्य करणत्वांशं स्वीकृत्य फलेन साकं सम्बन्धः भवतु। तदा अन्वयः कथं भवति इत्युक्ते यागेन स्वर्गं भावयेत्, यागेन इष्टं भावयेत्, यागेन साध्यं भावयेत्, फलं भावयेत् इति बोधः भवति। साध्यत्वांशम् आदाय गुणसम्बन्धः यदा क्रियते, गुणः नाम द्रव्यम् अङ्गम् इत्यर्थः। द्रव्यम् अथवा देवता भवति। प्रकृते गुणपदेन द्रव्यं स्वीकर्तव्यं। सोमः स्वीक्रियते। सोमेन यागं भावयेत् इति बोधः भवति। यतः यागस्य धात्वर्थस्य साध्यत्वेन अस्माभिः सम्बन्धः स्वीकृतः। सोमेन यागं भावयेत् इति। यागेन स्वर्गं भावयेत्,
सोमेन यागं भावेत् इति बोधः अत्र स्वीकुर्मः। सोमेन यागं भावेत् इति बोद्धं स्वीकुर्मः। एवञ्च करणत्वेन वा साध्यत्वेन वा सम्बन्धः भवति इति पूर्वपक्षिणा पृष्टं। तत्र सिद्धान्तिना उच्यते एवं स्वीक्रियमाणे विरुद्धत्रिकद्वयं भवति इति। त्रयाणां समूहः त्रिकं, यथा उद्देशत्वम् अनुवाद्यत्वं मुख्यत्वम् इति पदार्थत्रयमस्ति, अंशत्रयमस्ति। एवं उपादेयत्वं विधेयत्वं गुणत्वम् इति अंशत्रयमस्ति, धर्मत्रयमस्ति। त्रयाणां समूहः दृश्यते। एवं त्रयाणां समूहः त्रिकं भवति। त्रिकयोः द्वयं, त्रिकद्वयम्। अत्र एकं त्रिकं नास्ति। उद्देश्यत्वादिकम् एकं त्रिकं भवति, उपादेयत्वादिकम् अपरं त्रिकं भवति। एवं त्रिकयोः द्वयमस्ति। त्रिकयोर्द्वये विरोधोऽपि दृश्यते। विरुद्धञ्च तत् त्रिकद्वयञ्च विरुद्धत्रिकद्वयम्। एवं विरुद्धत्रिकद्वयम् इति कश्चन दोषः भवति। अर्थात् उद्देशत्वांशेन साकम् उपादेयत्वस्य विरोधो अस्ति। अनुवाद्यत्वांशेन साकं विधेयत्वांशस्य विरोधः अस्ति। मुख्यत्वेन साकं गुणत्वांशस्य विरोधो अस्ति। स्पष्टं ज्ञायते मुख्यत्वं गुणत्वम् इत्यत्र। गुणत्वं नाम अप्रधानत्वम्, अमुख्यत्वम् इत्यर्थः। मुख्यत्वं नाम प्रधानत्वम् इत्यर्थः। प्रधान अप्रधानयोर्मध्ये विरोधः लोके अस्माभिः सामान्यरूपेणैव ज्ञायते। मुख्य अमुख्ययोर्मध्ये विरोधः अस्ति। एवम् अनुवाद्यत्व विधेयत्वयोर्मध्येपि विरोधः अस्ति। यतः विधेयत्वं कस्य इत्युक्ते अज्ञातस्य। अज्ञातार्थज्ञापकः वेदभागः विधिः इति निरूपितम्। विधिना अज्ञातांशः विधीयते। अज्ञातांशस्यैव विधानम्। एवं यस्य विधेयत्वं नाम विधेयत्वांशः यत्र भवति सः पदार्थः अज्ञातः इति ज्ञायते। तेन साकं विरोधो भवति अनुवाद्यत्वम् इत्यत्र। अनुवाद्यत्वं कस्य इत्युक्ते ज्ञातस्य भवति। ज्ञातस्यैव पुनः कथनम् अनुवादः इति अनुवादस्य लक्षणम्। एवम् अनुवाद्यत्वं कस्य इत्युक्ते ज्ञातस्य। ज्ञातस्य अनुवाद्यत्वम्, अज्ञातस्य विधेयत्वम्। एवं ज्ञात अज्ञातयोर्मध्ये विरोधः अस्ति। एवम् उद्देश्यत्वम् उपादेयत्वम् इत्यत्रापि विरोधः दृश्यते। ज्ञातः पदार्थः उद्देश्यभूतो भवति। अज्ञातः पदार्थः उपादीयते। कृतिविषयः यः भवति सः उपादेयः। तत्र उपादेयत्वांशः भवति। एवं कृतिविषयस्य उपादेयत्वम्। एवम् उपादेयत्व उद्देश्यत्वयोर्मध्ये विरोधः, अनुवाद्यत्व विधेयत्वयोर्मध्ये विरोधः, मुख्यत्व गुणत्वयोर्मध्ये विरोधो अस्ति। एवं परस्परविरुद्ध अंशाः यजेत इत्यत्र धात्वर्थे यागे एव भवन्ति इति कश्चन दोषः। यतः यदा यागः प्रधानो भवति तस्मिन् क्षणे यागः अप्रधानः कदापि न भवति। एतद् लोकेपि दृष्टं। देशान्तरे कालान्तरे यः पदार्थः प्रधानः भवति सः कालान्तरे देशान्तरे अप्रधानः भवितुमर्हति। एकस्मिन् देशे एकस्मिन् काले सः प्रधानोपि भवति अप्रधानोपि भवति इति नास्ति। अतः यागस्यापि
यदा करणत्वेन साध्यत्वेन सकृत्सम्बन्धः एकदा सम्बन्धः स्वीक्रियते तदा विरुद्धत्रिकद्वयम् इति दोषः भवति। एतादृश अंशस्य निरूपणं ग्रन्थे कृतमस्ति। ग्रन्थस्य पङ्क्तिं पश्यामः। ननु यजेत इत्यत्र ननु आरभ्य प्रश्नः भवति। यजेत इत्यत्र यागस्य न करणत्वेन नापि साध्यत्वेन उपस्थितिः। केवलं यजेत इत्येव पदं श्रूयते। यागेन इति वा यागम् इति वा द्वितीया विभक्तिर्वा तृतीया विभक्तिर्वा न श्रूयते। अतः यागस्य करणत्वं साध्यत्वम् इत्यादिकं वक्तुं न शक्यते। यदि यागस्य करणत्वं स्यात् तर्हि करणत्व उपस्थापिका तृतीया विभक्तिः स्यात्। यागस्य यदा साध्यत्वं वक्तव्यं तदा साध्यत्व उपस्थापिका द्वितीया स्यात्। एवं करणत्वेन नापि साध्यत्वेन उपस्थितिः। यागस्य साधनत्वं यागस्य साध्यत्वम् इति ज्ञानं नास्ति, न भवति। कुतः? तद्वाचक तृतीयाद्यभावात्। करणत्वादिवाचक तृतीयाद्यभावात्। करणत्ववाचिका तृतीया नास्ति, साध्यत्ववाचिका द्वितीया नास्ति। अतः यागस्य साध्यत्वं साधनत्वम् इत्यादि विचारः मास्तु। पूर्वं कृतः यागेन सोमं सोमेन यागम् इति यागस्य एकदा साध्यत्वेन अन्वयः एकदा साधनत्वेन अन्वयः स्वीकृतः। तादृश अन्वयो मास्तु इति पूर्वपक्षिणा इदानीम् एवं स्वीकृत्य उक्तमस्ति। किन्तु तर्हि कथम् अन्वयः? किन्तु भावनायां यागसम्बन्धमात्रं प्रतीयते। यागेन भावनया साकं यागस्य केवलं सम्बन्धो अस्ति। यागसम्बन्धिनी भावना इति यजेत इति पदस्य अर्थः इति तेषाम् आशयः। यतः तृतीयादि विभक्तिः नास्ति, अतः यागस्य करणत्वं वा साध्यत्वं वा इति वक्तुं न शक्यते। केवलं धातुः पठितः, भावनाबोधकपदमस्ति, अतः धात्वर्थः यागः प्रतीयते एवं भावना प्रतीयते। तयोर्मध्ये कीदृशसम्बन्धः इति न ज्ञायते, केवलं सम्बन्धसामान्यं ज्ञायते। अतः यागसम्बन्धिनी भावना एतादृशरूपेण सम्बन्धरूपेण अन्वयो भवतु। यागसम्बन्धमात्रं प्रतीयते, भावनया साकं यागसम्बन्धो अस्ति इत्येव भवतु। यागस्य च भावनासम्बन्धः करणत्वेन साध्यत्वेन च सम्भवति। करणत्वेनापि सम्बन्धो भवति, साध्यत्वेनापि सम्बन्धो भवति। यतोहि केवलं सम्बन्धसामान्यं ज्ञातुं सः सम्बन्धः करणत्वरूपो वा भवति, साध्यत्वरूपो वा भवितुम् अर्हति। तत्र करणत्वांशम् आदाय फलसम्बन्धः। यागस्य करणत्वम् इति यदा स्वीकुर्मः साधनत्वं, तदा फलेन साकं सम्बन्धो भवति। यागेन इष्टं भावयेत्, यागेन फलं भावयेत् इति अन्वयः। साध्यत्वांशम् आदाय गुणसम्बन्धः। यागः साध्यम् इति यदा अन्वयं कुर्मः तदा गुणेन साकं सम्बन्धः, द्रव्येण साकं सम्बन्धः, सोमेन साकं सम्बन्धः, सोमेन यागम् इति अन्वयः। एवम् अन्वयं कुर्मः। गुणेन साकं यागस्य साध्यत्वेन अन्वयः, फलेन साकं यागस्य साधनत्वेन अन्वयः। एवं साध्यत्वेन साधनत्वेन द्वेधा अन्वयः भवितुम् अर्हति इति पूर्वपक्षिणा अङ्गीकृतम्। तदुपरि उच्यते मा एवं। यद्यपि भावनायां यागस्य सम्बन्धमात्रं प्रतीयते, मैवम् एवं नास्ति। कुतः? यद्यपि भवता उक्तं सम्यक् एव उक्तं। यजेत इत्येव पदमस्ति, यागस्य साध्यत्वं वा साधनत्वं वा न ज्ञायते, तद्बोधकपदं नास्ति। साध्यत्वबोधकपदं साधनत्वबोधकपदं किमपि नास्ति। अतः यागसम्बन्धिनी भावना इत्येव ज्ञायते। भावनायां यागस्य सम्बन्धमात्रं प्रतीयते, केवलं सम्बन्धः अस्ति, यागभावनयोर्मध्ये कश्चन सम्बन्धो अस्ति इत्येव प्रतीयते, ज्ञायते। तथापि करणत्वेन उपस्थितिदशायां यदा यागस्य करणत्वं सम्भवति, यागः यदा करणं तदा तस्यां दशायां तस्याम् अवस्थायां न साध्यत्वेन उपस्थितिः, यागस्य साध्यत्वं न भवति। यस्मिन् क्षणे यागः साधनं भवति तस्मिन्नेव क्षणे यागः साध्यं न भवति।
कुतः? विरोधात्। तदा विरोधो भवति। साध्यत्वसाधनत्वयोर्मध्ये विरोधो भवति। विरुद्धत्रिकद्वयापत्तेश्च अपरः दोषः कः इत्युक्ते विरुद्धत्रिकद्वयम् इति दोषः पूर्वं निरूपितः। उद्देशत्व उपादेयत्वयोर्मध्ये विरोधो अस्ति। अनुवाद्यत्व विधेयत्वयोर्मध्ये विरोधो अस्ति। मुख्यत्व गुणत्वयोर्मध्ये विरोधो अस्ति। यदा यागस्य अनुवाद्यत्वं, यदा यागस्य उद्देशत्वं, यदा यागस्य मुख्यत्वं, तस्मिन् क्षणे यागस्य विधेयत्वं, यागस्य उपादेयत्वं, यागस्य गुणत्वम् इति न भवति। यतः द्वयोः अंशयोर्मध्ये विरोधो अस्ति। अतः यस्यां दशायां यागस्य साध्यत्वं तस्यां दशायां यागस्य साधनत्वं वक्तुं न उचितम्। तदवश्यं यागेन स्वर्गं भावयेत् इति करणत्वेन अन्वये सति एकवारं तर्हि फलेन साकम् अन्वयः कर्तव्यः। यागेन स्वर्गं भावयेत् इति कश्चन बोधः सम्पादनीयः। पश्चात् नाम तदनन्तरकाले तस्मिन्नेव क्षणे नास्ति। यदि तस्मिन्नेव क्षणे अन्वयः स्वीक्रियते तादृशरूपेण तदा विरुद्धत्रिकद्वयं विरोधः इत्यादि दोषाः भवन्ति। अतः पश्चात् तदनन्तरं सोमेन यागं भावयेत्, सोमरूपगुणेन साकं यागस्य अन्वयः कर्तव्यः इति साध्यत्वेन अन्वयः वक्तव्यः। एवं अनन्तरमेव यागस्य साध्यत्वेन अन्वयः। पूर्वम् एकवारं यागस्य साधनत्वेन अन्वयः, तदनन्तरक्षणे यागस्य साध्यत्वेन अन्वयः भवतु। ततश्च एवं स्वीकुर्मश्चेत् विरुद्धत्रिकद्वयापत्तिः इति दोषो नास्ति। परन्तु अपरः दोषः जायमानो अस्ति, वाक्यभेदः। वाक्यभेदः इति कश्चन दोषः जायमानः अस्ति। वाक्यं भिद्यते। यतः वेदवाक्यम् एकमेव अस्ति, सोमेन यजेत इति। तस्य अर्थः बोधः अस्माभिः द्वेधा कल्पितः। यागेन स्वर्गं भावयेत् इति एकः बोधः, सोमेन यागं भावयेत् इति अपरः बोधः। एवं बोधद्वयं कल्पितम् इत्यतः वाक्यभेदो भवति। न च प्रत्ययाभिहितभावनास्वरूपे यागस्वरूपमात्रम् अन्वेति इति वक्तुं युक्तम्। प्रत्ययस्य अर्थः भवति भावना, प्रत्ययेन अभिहिता भवति, उक्ता भवति भावना। तादृशभावनायाम् अथवा भावनायाः स्वरूपे यागस्वरूपमात्रम् अन्वेति। स्वरूपेण यागस्य अन्वयो भवतु, कारकत्वेन रूपेण मास्तु। केवलं करणत्वेन वा अथवा साध्यत्वेन वा अन्वयो मास्तु, केवलं यागत्वेन अन्वयो भवतु इत्यपि वक्तुं न शक्यते वाक्यभेदपरिहारार्थं। कारकाणामेव क्रियान्वयात्। भावना नाम कृतिः, कृतौ कस्य अन्वयः, क्रिया, तादृशक्रियायां कस्य अन्वयः इत्युक्ते कारकाणामेव अन्वयः। कर्तृकारकस्य, कर्मकारकस्य, करणकारकस्य, एवं कारकस्यैव अन्वयः। केवलं स्वरूपमात्रेण अन्वयो न भवति। तत्सिद्धं सोमस्य न सामानाधिकरण्येन वैयाधिकरण्येन वा अन्वयः सम्भवति। एवञ्च पूर्वं सामानाधिकरण्येन अथवा एकरूपेण अन्वयः उक्तः। गौणसामानाधिकरण्यम् उक्तम् एकरूपतया, अर्थात् सोमेन यागेन इति एकरूपता आसीत्। द्वयोः अपि, सोमस्यापि यागस्यापि करणत्वम् आसीत्, एकरूपता आसीत्। तादृशरूपेणापि अन्वयो न भवति इति पूर्वमुक्तम्। अनन्तरं वैयधिकरण्येनापि अन्वयो न भवति इत्युक्तम्। एकवारमेव यागस्य साध्यत्वेन साधनत्वेन रूपेणापि अन्वयो भवतु इत्यपि उक्तं, तदपि न भवति। कालान्तरे भवतु इत्युक्तं, तदपि न भवति। एवं सामानाधिकरण्येन वा वैयधिकरण्येन वा सोमयागयोः अन्वयः न सम्भवति इत्यतः लक्षणां स्वीकृत्यैव अन्वयः वक्तव्यः। सोमवान् यागः इत्येव मत्वर्थलक्षणा स्वीकर्तव्या भवति। सोमवता यागेन इष्टं भावयेत् इत्येव शाब्दबोधः भवति। सोमेन यजेत इति वाक्यस्य इति एतादृश अर्थः भवति एतादृशपङ्क्तेः। एवं
प्रकृतविषये यागस्य करणत्वं साध्यत्वं सकृत् स्वीकृत्य यागेन स्वर्गं भावे सोमेन यागं भावेत् इति एकदा अन्वयः युगपदेव अन्वयः पूर्वपक्षिणा पृष्टः। अनन्तरं विरुद्धत्रिकद्वयम् इति दोषाः भवति इति सिद्धान्तिना उक्तं। वाजपेयेन स्वराज्यकामो यजेत इत्यत्रापि अयम् अंशः निर्दिष्टः। वाजपेयेन यागं भावेत्, यागेन फलं भावेत् इति पूर्वपक्षिणा अन्वयः कल्पितः। एवं स्वीक्रियमाणे उद्देशत्वम्, अनुवाद्यत्वं, मुख्यत्वम् एवम् उपादेयत्वं, विधेयत्वं, गुणत्वम् इति अंशेषु विरोधः भवति। उद्देशत्व उपादेयत्वयोः, अनुवाद्यत्व विधेयत्वयोः, मुख्यत्व गुणत्वयोः विरोधो भवति। एवं विरुद्धत्रिकद्वयं तत्परिहारार्थं यदि कालान्तरे यदि करणत्वेन वा अथवा साध्यत्वेन वा अन्वयः क्रियते तदा वाक्यभेदः इति दोषो भवति। अतः एतादृश अन्वयो न भवति इति अस्मिन् अंशे निरूपितं। सर्वेभ्यः धन्यवादाः।